श्री दत्तात्रेय द्वादशनाम स्तोत्रम्। अस्य श्री दत्तात्रेय द्वादशनाम स्तोत्रमन्त्रस्य परमहंस ऋषिः श्री दत्तात्रेय परमात्मा देवता अनुष्टुप छन्दः सकलकामना सिद्ध्यर्थे जपे विनियोगः। प्रथमस्तु महायोगी द्वितीय प्रभुरीश्वरः तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः पंचमो ज्ञानविज्ञानं षष्ठः स्यात् सर्वमङ्गलं सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः नवमो नन्ददेवेशो दशमो नन्ददायकः एकादशो महारुद्रो द्वादशो करुणाकरः। एतानि द्वादशनामानि दत्तात्रेयमहात्मनः मन्त्रराजेति विख्यातं दत्तात्रेयहरपरः क्षयोपस्मारकुष्ठादि तापज्वरनिवारणं राजद्वारे पदे घोरे संग्रामेषु जलान्तरे गिरे गुहान्तरे रण्ये व्याघ्रचोरभयादिषु आवर्तने सहस्रेषु लभते वाञ्छितं फलं त्रिकाले यः पठे नित्यं मोक्षसिद्धिमवाप्नुयात् दत्तात्रेय सदा रक्षेत् यदा सत्यं न संशयः विद्यार्थी लभते विद्या रोगी रोगात् प्रमुच्यते अपुत्रो लभते पुत्र दरिद्रो लभते धनम् अभार्यो लभते भार्या सुखार्थी लभते सुखम् मुच्यते सर्वपापेभ्यो सर्वत्र विजयी भवेत्। इति श्री दत्तात्रेय द्वादशनाम स्तोत्रम्।